इदं नमः कार्पण्यदोषोपहदस्वभाव पृच्छामि त्वां धर्मसम्मूढचेता यस्य निश्चितं ब्रूहि तन्मे शिष्यस्येयं शाजिमां त्वां प्रपन्नम् स्वाहा इदं कृष्णाय इदं नमः नत्वैवाहं जातु नाशं नत्वं नेमे जनाधिपा तथैव न भविष्यामः सर्वे वयमतः परम् स्वाहा इदं कृष्णाय इदं नमः देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ते धीरस्तत्र न मुह्यति स्वाहा इदं कृष्णाय इदं नमः मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदा आगमापायिनो नित्यं शान्तिदुष्टस्य भारत स्वाहा न जायते म्रियते वा कदाचित् न्यायं भूत्वा भविता वा न भूय अजो नित्यं शाश्वतोऽयं पुराणो नान्यते हन्यमाने शरीरे स्वाहा वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि स्वाहा नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावक न चैनं न कलिदन्तापो न शोषयति मारुता स्वाहा जातस्य ध्रुवमृत्यो ध्रुवं जन्ममृतस्य च तस्मात् परिहार्याते न त्वं शोचितुमर्हसि स्वाहा नैयाभिकमनाशोऽस्ति प्रत्यवायो न विद्यते तल्पमस्य च धर्मस्य त्रायते महतो भयात् स्वाहा व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन भविष्याकारणता च बुद्धयो व्यवसायिनां स्वाहा भोगैश्वर्य प्रसक्तानां तयापहत चेतसां व्यवसायात्मिका बुद्धि समाधो न विधीयते स्वाहा त्रैगुण्य विषया वेदा निस्त्रघ्निर्भवार्जुन निर्द्वन्द्व नित्यसत्त्वस्थ निर्योगक्षेम आत्मवान् स्वाहा कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गस्व कर्मणि स्वाहा दुःखेष्वनुदिग्नमना सुखेषु विगतस्पृहा शीतरागभयक्रोधा स्थितदूरमधिगच्छते स्वाहा विषया विनिवर्तन्ते निराहारस्य देहिन रसवर्जनसत्त्वस्य परं दृष्ट्वा निवर्तते स्वाहा ध्यायतो विषयान् पुंसा सङ्गस्येषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते स्वाहा क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात्